कुण्डली चक्रे विक्रम्युदिशासनः शब्दादिकः शब्दसः शिशिरशर्वरीकरः अक्रूरप्रेषदो दक्षो दक्षिणक्षमिणाम्बरः विद्वत्तमो वीतभयः पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः वीरः रक्षणः सन्तो जीवनः पर्यवस्थितः अनन्तरूपोऽनन्तश्रीर्जितमन्युर्भयापः चतुरस्रो गभीरात्मा विदिशो व्यादिशो दिशः अनादिर्भुर्भुवो लक्ष्मी सुवीरो रुचिराङ्गरः जननो जनजन्मादिर्भीमो भीमपराक्रमः आधारनिलयो धाता पुष्पः सप्रजागरः भूर्भुवसत्पदाचार प्राणुरप्रणवप्रणः प्रमाणम् प्राणनिलय प्राणभृत्प्राणजीवनः तत्त्वम् तत्त्वविदेकात्मा जन्ममृत्युजरादिकः भूर्भुवस्वस्तरुस्तारः सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञभृद्यज्ञभृद्यज्ञी यज्ञभृग्यज्ञसाधनः यज्ञाङ्गकृद्यज्ञगुह्यमन्नमन्नादेव च आत्मयोनि स्वयं जातो वैखानः सामगायनः देवकी नन्दनः स्रष्टा यदेशः पापनाशनः शङ्खबृह्नन्दके चक्रे शारम् धन्वा गदाधरः रथाङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधः सर्वप्रहरणायुधो नमैते। रूपे सुंदर सावळा गे माए सावळा गे माए रूपे सुंदर सावळा गे माए सावळा गे माए वेणु वाजवी वृंदा